नमो नमः नमः सर्वेभ्यः मित्राणि भवतां समेषां हार्दं स्वागतम्। अधुना वयं मेघदूतस्य प्रथमा परीक्षा या आसीत् तस्याः परीक्षायाः प्रश्नपत्रम् आलोचयामः। अत्र 50 प्रश्नाः सन्ति। प्रत्येकमपि प्रश्नः परीक्षा उपयोगी अस्ति। अतः भवन्तः किञ्चित् सावधानं पश्यन्तु। ये छात्राः परीक्षाम् अलिखन् तेषां कृते धन्यवादाः। भवतां सर्वेषां कृते शुभकामनाः अपि वितीर्यन्ते। अस्तु, आरभामहे। तर्हि अत्र प्रथमपरीक्षायां ये प्रश्नाः निर्मिताः ते तु परिचयं पुनः आदितः दशमश्लोकं यावत् आधारीकृत्य प्रश्नाः निर्मिताः सन्ति। पुनः अस्मिन्नेव सप्ताहे इतोपि परीक्षाद्वयं भविष्यति, तत्र अवशिष्टान् श्लोकान् आदाय। तर्हि प्रथमं प्रश्नं पश्यामः। मेघदूतस्य रचयिता कः? सरलः प्रश्नः अस्ति। भासः, कालिदासः, भर्तृहरिः, दण्डी। तर्हि कालिदासः एव मेघदूतस्य रचयिता अस्ति। पश्यतु, यद्यपि प्रश्नः सरलः परन्तु परीक्षा उपयोगी अस्ति। प्रत्येकं परीक्षां मनसि निधाय प्रश्नपत्रं निर्मितं, प्रत्येकं छात्रस्य स्तरदृष्ट्या प्रश्नपत्रं निर्मितम् अस्ति। अतः इदं प्रश्नपत्रं सर्वेषां छात्राणां कृते प्रत्येकं परीक्षायै आवश्यकी भविष्यति। मेघदूतम् अस्ति। मेघदूतं कीदृशं? महाकाव्यं, चम्पूकाव्यं, खण्डकाव्यं, गद्यकाव्यं। मेघदूतं कीदृशं वर्तते? मेघदूतं तु खण्डकाव्यम् अस्ति। मेघदूतं नास्ति गीतिकाव्यं, दूतकाव्यं, खण्डकाव्यं, गद्यकाव्यं। तर्हि मेघदूतं गीतिकाव्यमस्ति, दूतकाव्यमस्ति, खण्डकाव्यमस्ति, गद्यकाव्यं नास्ति। तर्हि उत्तरं भविष्यति गद्यकाव्यं। मेघदूतस्य कथानकस्य उपजीव्यम् अस्ति। कथानक, मेघदूते या कथा अस्ति तस्याः कथायाः उपजीव्यं किमस्ति? ब्रह्मवैवर्तपुराणं। तत्र ब्रह्मवैवर्तपुराणे एषा कथा वर्णिता आसीत्। तामेव कथाम् आश्रित्य कालिदासेन मेघदूतं रचितम्। मेघदूतस्य कुबेरशापवृत्तान्तस्य उपजीव्यं किमस्ति? कुबेरशापवृत्तान्तविषयः कुतः आनीतः? तर्हि पद्मपुराणं वर्तते उपजीव्यं। मेघदूतस्य दूतकल्पनायाः उपजीव्यं किमस्ति? रामायणं वर्तते। पश्यतु, रामायणे यथा हनुमान् दूतत्वेन लङ्कां जगाम, तथैव अत्रापि मेघः दूतरूपेण रामगिरितः अलकापुरीं यावत् गच्छति। तर्हि दूतस्य परिकल्पना रामायणं ग्रन्थमाधारीकृत्य कालिदासेन कृता। अतः रामायणमेव उपजीव्यमस्ति दूतकल्पनायाः। मेघदूतस्य कति भागाः सन्ति? 5, 2, 3, 4। तर्हि तत्र 2 भागौ स्तः, पूर्वमेघः उत्तरमेघः त्वेन। मेघदूतस्य श्लोकसङ्ख्या वर्तते का? पश्यतु, अहं मेघदूतस्य श्लोकसङ्ख्याविषये किञ्चित् वदामि। 115 श्लोकाः सन्ति, प्लस् 6 श्लोकाः प्रक्षिप्ताः सन्ति अथवा उत्क्षिप्ताः सन्ति, आहत्य 121 भवति। परन्तु बहुषु परीक्षासु 121 विकल्पः नास्ति। पश्यतु, अत्रापि 121 नास्ति। तर्हि 115 एव सम्यक् भविष्यति। तर्हि उत्तरं भविष्यति 115। 15 श्लोकाः वर्तन्ते। मेघदूतस्य पूर्वमेघे कति श्लोकाः सन्ति? पूर्वमेघे श्लोकसङ्ख्या का? तर्हि पूर्वमेघे 63 श्लोकाः वर्तन्ते। उत्तरमेघे श्लोकसङ्ख्या का अस्ति? मेघदूतस्य 52 श्लोकाः सन्ति। आहत्य तत्र 115 श्लोकाः भवन्ति। मेघदूते उत्क्षिप्तश्लोकाः अथवा प्रक्षिप्तश्लोकाः कति? 6 श्लोकाः सन्ति। यदा 115 प्लस् 6 मिल्यते तदानीमेव आहत्य 121 श्लोकाः भवन्ति। मेघदूतस्य नायकः कः? प्रश्नः बहु सरलः अस्ति, परन्तु परीक्षायै आवश्यकता वर्तते। तर्हि मेघदूतस्य नायकः कः? किन्नरः, वणिक्, राजा, यक्षः। तर्हि यक्षः वर्तते। अत्र वणिक् इत्यत्र टङ्कणे दोषः अस्ति। वणिक् एकमेव पदम्। तदनन्तरं यक्षस्य नाम किं? प्रश्नः महत्त्वपूर्णः अस्ति। यक्षस्य नाम किं वर्तते? हेममाली, वनमाली, हेमयक्ष, विशालाक्ष। बहवः चिन्तयन्ति विशालाक्षी अस्ति यक्षिण्याः नाम, तर्हि विशालाक्षः भवति यक्षस्य नाम। तथा नास्ति, हेममाली वर्तते। एतत् उत्तरं सम्यक् भवति, हेममाली। यक्षिण्याः नाम वर्तते। यक्षिण्याः नाम किं? हेममाली, हेममालिनी वा? नास्ति, यक्षिण्याः नाम तु विशालाक्षी अस्ति। मेघदूतस्य श्लोकाः केन छन्दसा रचिताः? प्रत्येकमपि श्लोकः एकेनैव छन्दसा रचिताः वर्तते। तर्हि तत्र किं छन्दः अस्ति? मन्दाक्रान्ताछन्दः। मन्दाक्रान्ताछन्दसः लक्षणं किं? मन्दाक्रान्तां बुधिरसनगैर्मोभनौ तौ गैग्म इति। मेघदूतस्य अङ्गीरसः वर्तते। मुख्यरसः कः? अङ्गीरसः कः? करुणः, शृङ्गारः, हास्यः, वीरः। तर्हि शृङ्गारः वर्तते। मेघदूते कीदृशः शृङ्गारः वर्तते?
पश्यतु मेघदूतस्य शृङ्गाररसः अस्ति मुख्यः, परन्तु शृङ्गारस्यापि भेदद्वयम्। एकः संभोगः, एकः विप्रलम्भः। संभोगः नाम प्लस्, विप्रलम्भः नाम माइनस्। तर्हि यत्र नायिका नायिकयोः मेलनं भवति तत्र संभोगः, यत्र नायिका नायकः विच्छेदः भवति परन्तु तत्र विप्रलम्भशृङ्गारः। तर्हि अत्र विप्रलम्भशृङ्गारः अस्ति। मेघदूतस्य रीतिः नाम शैली का अस्ति? पाञ्चाली, गौडी, वैदर्भी उपरोक्तत्रयं। तर्हि वैदर्भीरीतिः अस्ति। अलकापुराधीशः कः? अलकापुरस्य अधीशः कः अस्ति? कुबेरः, यक्षः, शिवः, मेघः। तर्हि अलकापुरस्य अधीशः तु भवति स्वामी भवति कुबेरः। यक्षस्य दूतः वर्तते। यक्षस्य दूतः कः? हंसः, पवनः, मेघः, गजः। तर्हि मेघः वर्तते दूतः। मेघस्य यात्रारम्भस्थानं, कुतः सः यात्राम् आरभते? तर्हि यात्रारम्भस्थलं किमस्ति? कैलासगिरिः, प्रालयाद्रिः, आम्रकूटपर्वतः, रामगिरिः। रामगिरिः वर्तते। मेघस्य गन्तव्यस्थानं किं? लक्ष्यस्थानं किम् अस्ति? कियत्पर्यन्तं सः गच्छति? मेघस्य गन्तव्यस्थानं तु अलकापुरी अस्ति। पश्यतु, आरम्भस्थानं रामगिरि, गन्तव्यस्थानम् अलकापुरी। यक्षः कुत्र शापग्रस्तः सन् कालम् अयापयत्? तर्हि कुत्र अयापयत् शापग्रस्तः सन्? पश्यतु, अत्र प्रश्नः एवं भवति, यक्षः शापग्रस्तः सन् कुत्र कालम् अयापयत्? तर्हि कुत्र कालम् अयापयत्? रामगिरौ इति। जानकतनया स्नानपुण्योदकेषु रामगिर्याश्रमेषु। अत्र रामगिर्याश्रमेषु इति बहुवचनं यक्षस्य चञ्चलतां प्रदर्शयति। यक्षः कियन्तं कालं यावत् शापग्रस्तः आसीत्? एकवर्षं यावत् वर्षभोग्येन भर्तुः शापेन अस्तङ्गमितमहिमासः वसतिं चक्रे। यक्षस्य भर्ता कः? यक्षस्य भर्ता नाम स्वामी। तर्हि यक्षस्य स्वामी कः अस्ति? कुबेरः वर्तते। परन्तु कुबेरस्य स्वामी महादेवः। वर्षभोग्येन इति पदे णत्वविधानं करोति। कुमति च एतदेव मल्लिनाथे, नाम अत्र भवन्तः द्रष्टुं शक्नुमति मल्लिनाथस्य टीकायामपि। तर्हि अत्र रसाभ्यां नूनः समानपदे अट्कुप्पां नुम्बेबायेपि इति सूत्रद्वयं समानपदे नकारस्य नकारविधानं कुर्वन्ति। परन्तु कुमति च किं करोति? समासविधाने। यत्र पूर्वपदे रकारशकार भवति, यथा अत्र वर्ष इत्यत्र अस्ति, पश्यतु रकारशकार अस्ति, तदनन्तरं भोग्य इत्यस्ति। तर्हि भोग्येन इति यदा भवति नकारस्य नकारविधानं करोति समासे सति। तर्हि कुमति नाम कवर्गयुक्तं पदं। तर्हि अत्र भोग्य इत्यत्र गकारः अस्ति, कवर्ग। तर्हि कवर्ग अस्ति, अतः पूर्वपदे विद्यमानस्य निमित्तस्य आधारेण तत्र नकारस्य नकारविधानं करोति कुमति च। मेघदूते यक्षानुसारं शापविमुक्ते कति मासाः अवशिष्टाः सन्ति? तत्र 4 मासाः अवशिष्टाः सन्ति। 8 मासाः तु यापिताः सन्ति, नाम समाप्ताः। यक्षस्य विशेषणं नास्ति। एषः प्रश्नः अशुद्धः आसीत्। भवतां कृते यदा प्रश्नपत्रं दत्तम् आसीत् पुनः शुद्धीकृतं वर्तते। तर्हि यक्षस्य विशेषणं नास्ति। शापेन स्तङ्गमितमहिमा अवलाविप्रयुक्तः कनकवलयभ्रंसरित्प्रकोष्ठः इति नाम यक्षस्य विशेषणं वर्तते, परन्तु आश्लिष्टसानुः मेघः अस्ति, अतः यक्षस्य विशेषणं न वर्तते। यक्षः कस्मिन् मासे मेघं ददर्श? मेघस्य दर्शनं कदा करोति यक्षः? आषाढस्य प्रथमदिवसे अथवा आषाढमासे। वप्रक्रीडायां न अन्तर्भवति। वप्रक्रीडायाम् अन्तर्भावः न भवति। कस्य? उत्खातकेली शृङ्गाद्यैः वप्रक्रीडा निगद्यते इति शब्दार्णवकोशे आगच्छति। तर्हि उत्खातः, केलिः, शृङ्गः तु वप्रक्रीडायाम् अन्तर्भवति, परन्तु सानुः अन्तर्न भवति। कौतुकाधानहेतुः कः? कौतुकस्य आधानं कौतुकाधानं। कौतुकाधानस्य हेतुः नाम कारणं किमस्ति? तडित्। तडित् नाम विद्युत्। जलदः, मेघः, हंसः, कुवलयः। तर्हि जलदः मेघः एव। राजराजस्य इति विशेषणं कस्य वर्तते? राजराजकः कुबेरः। तर्हि राजराजस्य इति विशेषणं कुबेरस्य, नाम यक्षस्वामी यः कुबेरस्य वर्तते। सुखिनः चेतः कदा अन्यथा वृत्तिः भवति? सुखी जनः यः अस्ति तस्यापि मनः इतस्ततं भवति, तस्यापि चेतः इतस्ततः भवति। कदा? मेघालोके, मेघस्य दर्शने। कण्ठाश्लेषप्रणयी कः? कुबेरः, स्कन्दः, मेघः, यक्षः। कः कण्ठाश्लेषप्रणयी? प्रियायाः कण्ठालिङ्गनार्थिकः यक्षः। प्रत्यासन्ने नभसि इत्यत्र कः मासः गृह्यते? नभसि इत्यनेन कस्य मासस्य ग्रहणं भवति? श्रावणमासः। पश्यतु, नभसि इति आकाशे, नभसि इति श्रावणे। तर्हि नभ इति पदं श्रावणमासस्य नाम समानार्थकशब्दः अस्ति।
दयिता नाम किं भार्या, दयिता नाम भार्या पत्नी कान्ता इति जाया। व्याजहार इत्यत्र कः लकारः बि उपसर्गपूर्वकम् आङ् उपसर्गपूर्वकं हरणे हृञ्यहरणे धातु लिट् लकार वर्तते। मेघे न विद्यते किं तत्त्वं नास्ति मेघे, धूमः ज्योतिः सलिलं मरुत् वर्तते परन्तु पृथ्वी नास्ति, न विद्यते इति। गुह्यकः कः, गुह्यकः कः अस्ति, यक्षः वर्तते गुह्यकः। चेतना चेतनेषु प्रकृतिकृपणः के भवन्ति, लोभिनः उभुक्षितः मूढः कामार्तः। तर्हि कामार्ताः चेतना चेतनेषु प्रकृतिकृपणः भवन्ति। इदानीं चेतनं किम् अचेतनं किम् इति परिगणयितुमपि न शक्नुवन्ति। यथा स्थितिः यक्षस्य अस्ति, इदानीं कामातुरः सः कामार्ता अस्ति, अतः अचेतनं मेघमपि दूतत्वेन प्रेषयति। मेघः केषां वंशे जातः, असुराणां पुष्करावर्तकानां गन्धर्वाणां किन्नराणां। तर्हि पुष्करावर्तकानां, पुष्कर आवर्तक इति मेघस्य नाम अस्ति, प्रसिद्धाः मेघाः सन्ति, तेषां वंशे अयं मेघः जातः इति कथयति यक्षः। मेघः कस्य प्रकृतिपुरुषः, भानोः विष्णोः मघोनः गगनस्य। मघोनः प्रकृतिपुरुषः अस्ति। कथं, मघोनः नाम इन्द्रस्य, मघवन् इन्द्र वर्तते। लब्धकामा याचा कस्मिन् वरं न भवति, पश्यतु मोघा याचा अधिगुणे वरं भवति, परन्तु लब्धकामा नाम याचना यदि सफला भवति चेदपि अधमे जने न भवति वरं, तर्हि अधमे इति वरं न भवति। याचा मोघा वरमधिगुणे नाधमे लब्धकामा, न अधमे लब्धकामा याचा इति। बाह्योद्यानस्थितहरशिरश्चन्द्रिकाधौतहर्म्य, बाह्य उद्याने यः हरः अस्ति शिवः, तस्य मस्तके विद्यमानस्य चन्द्रस्य किरणद्वारा धौतहर्म्या का अलका। यक्षेश्वराणां वसतिः वर्तते, यक्षेश्वराणां यक्षाणां वसतिः कुत्र, अलका वर्तते। पवनपदवी वर्तते, पवनपदवी कः, मेघः यक्षः आकाशः इन्द्रः। पश्यतु पवनपदवीम् आरूढः अस्ति मेघः, परन्तु पवनस्य पदवी कः, आकाशः वर्तते। मेघस्य कस्मिन् भागे चातकः नदति, मेघस्य कस्मिन् भागे, वामश्चायं नदति, चातकः सगन्धः भवति, सगन्धः चातकः वामभागे नदति, नाम शब्दं करोति। काः मेघं सेविष्यन्ते, कालिदासस्य उक्तिः वर्तते, तत्र बलाकाः मेघं सेविष्यन्ते। दिवसगणना तत्परा वर्तते, पश्यतु दिवसगणना तत्परा इत्यत्र स्त्रीलिङ्ग, तर्हि स्त्रीलिङ्ग पश्यतु उभयोः, हेममाली नाम यक्षः अपि दिवसगणना अस्ति, दिवसगणना तत्परः, विशालाक्षी दिवसगणना तत्परा, उभयोः दिवसं नाम उभाभ्यां दिवसः गण्यते, परन्तु अत्र स्त्रीलिङ्गे प्रश्नः अस्ति, तर्हि विशालाक्षी भवति दिवसगणना तत्परा। कः विप्रयोगे अङ्गनानां हृदयं रुणति, अङ्गनानां नाम स्त्रीणां हृदयं कुसुमसदृशम् अस्ति। यदा विप्रयोगः भवति, वियोगः भवति, तर्हि वियोगसमये कः हृदयं रुणद्धि, रक्षति, आशाबन्धः, नाम ताः स्त्रियः आत्महत्यां न कुर्वन्ति, जीवन्ति इत्यर्थः। सद्यः पाति भवति आशाबन्धः। कीदृशः पवनः मेघं मन्दं मन्दं नुदति, मेघस्य नोदनं प्रेरकः अस्ति पवनः, परन्तु पवनः इदानीं कीदृशः, अनुकूलः प्रतिकूलः शीतलः उष्णः, अनुकूलः पवनः अस्ति। तर्हि अनुकूलः पवनः मेघं किञ्चित् मन्दं मन्दं नुदति। तर्हि इमे प्रश्नाः प्रमुखाः आसन्, परीक्षायामपि प्रदत्ताः सन्ति। एतेषां प्रश्नानाम् अस्माभिः उत्तरं दत्तम्। इदानीम् अस्माभिः अवलोकयितुं शक्यते कति प्रश्नाः समाहिताः अथवा कति प्रश्नानाम् उत्तराणि शुद्धानि सन्ति। अधुना पश्यामः, अत्र सब्मिट् कुर्मः, तत्र स्कोर् अपि ज्ञातुं शक्यते, 50 तः 50। तर्हि भवन्तः अपि एवं प्रकारेण परीक्षां लिखन्तु। डिस्क्रिप्षन् मध्ये लिङ्क् दत्तमस्ति, भवद्भिः अपि प्रत्येकं प्रश्नः ज्ञातव्यः। अस्तु मित्राणि, यदि भवन्तः चिन्तयन्ति अयं प्रयासः भवतां सफलतायै उपकाराय कल्पते, तर्हि भवन्तः पश्यन्तु। यदि भवतां प्रतिपुष्टिः अस्ति तर्हि प्रतिपुष्टिं यच्छन्तु। पुनः यदि भवन्तः चिन्तयन्ति मम परिश्रमः मम प्रयासः अन्येषां परीक्षार्थिनां कृते छात्राणां कृते च उपकाराय कल्पते, तर्हि भवन्तः अन्यत्र प्रेषयन्तु, अन्यान् प्रेरयन्तु, येन सर्वेपि सफलाः भवेयुः, सर्वेपि परीक्षार्थिनः जीवने सफलाः भवन्तु इति शुभकामना वर्तते। अस्तु, वयं पुनर्मिलामः। जयतु भारतं, जयतु संस्कृतं। धन्यवादाः।